सुख कुछ मैं नहीं, छूटे सब उत्पात। बार बार कर जोर कार, सविनय करु पुकार। साधु संग मई देहनितो, परम गुरु दातार। साधु संग मई देहनितो, परम पिता दातार। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देव महेश्वर, गुरुरेव परं ब्रह्म, तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं, तत्पदं दर्शितं येन, तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जन शलाकया, चक्षुरुन्मीलितं येन, तस्मै श्री गुरवे नमः। स्थावरं जङ्गमं व्यक्तं येन कृत्स्नं चराचरं, तत्पदं दर्शितं येन, तस्मै श्री गुरवे नमः। चिद्रूपेण परिव्यक्तं प्रव्यक्तं सचराचरं, तत्पदं दर्शितं येन, तस्मै श्री गुरवे नमः। न गुरुरधिकं दत्तं न गुरुरधिकं तपो, तत्त्वज्ञानात् परं नास्ति, तस्मै श्री गुरवे नमः। मन्नाथो श्री जगन्नाथो मत्गुरु श्री जगद्गुरु, मदात्मा सर्वभूतात्मा, तस्मै श्री गुरवे नमः। गुरुरादि गुरु परं दैवतं, गुरु परो नास्ति, तस्मै श्री गुरवे नमः। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं, द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादि लक्ष्यम्, एकं नित्यं विमलं चलं सर्वधी साक्षिभूतं, भवातीतं त्रिगुणैकं सद्गुरुं नमामि, सद्गुरुं नमामि।